जयत्यतिबलो रामो लक्ष्मणस्य महाबलः राजा जयितु सुग्रीवो राघवेनाभिपालितः। श्री आञ्जनेय सहस्रनामस्तोत्रम्। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नघोजरः। अमृत्युर्वीरवीरस्य ग्रामवासो जनाश्रयः। धनदो निर्गुणः शूरो वीरो निधिपतिर्मुनिः। पिङ्गाक्षोः वरदो वाङ्मी सीताशोकविनाशकः। शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधराः। पिङ्गकेशपिङ्गरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः। आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणः प्रकृतिस्थिरः। विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्वपः। विश्वात्मा विश्वासेव्योऽध विश्वो विश्वहरो रविः। विश्वचेष्टो विश्वगम्यो विश्वध्येयः कलाधरः। प्लवङ्गमः कपिश्रेष्ठोः ज्येष्ठोः विद्यावनेचरः। बालो वृद्धो युवा तत्त्वं तत्त्वगम्या सुखो ह्यजः। अङ्गनासूनुरव्यग्रो ग्रामशान्तो धराधरः। भूर्भुवस्वर्महर्लोको जनलोकस्तपोव्ययः। सत्यमोङ्कारगम्यस्य प्रणवो व्यापकोमलः। शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुनप्रियः। गोष्पदीकृतवारासिः पूर्णकामो धरापतिः। रक्षोघ्नः पुण्डरीकाक्ष शरणागतवत्सलः। जानकी प्राणदाता च रक्षः प्राणापहारकः। पूर्णसत्त्वः पीतवासाः दिवाकरसमप्रभः। द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः। रक्षोघ्नो रामदूतश्च साकिनी जीवहारकः। भुभुक्कारहताराति गर्वः पर्वतभेदनः। हेतुमान् प्रांशुबीजं च विश्वकर्ता जगद्गुरुः। जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः। जगत्पिता हरिश्रीशो गरुडस्मयभञ्जनः। पार्थध्वजो वायुपुत्रो मितपुच्छो मितप्रभः। ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्ठ एव च। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः। कल्पस्थायी चिरञ्जीवी प्रसन्नस्य सदाशिवः। सन्नतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः। कीर्तिः कीर्तिप्रदश्चैव समुद्रश्रीपदशिवः। उदधिक्रमणो देवा संसारभयनाशनः। वार्धिबन्धनकृद्विश्वतेजा विश्वजेता विश्वप्रतिष्ठितः। लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामदूतः कृष्णस्य लङ्काप्रासादभञ्जनः। कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः। विश्वभोक्ता च मारीघ्नो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः। समीरतनुजो वीरो वीरमारो जयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः। देवेशो जितरोधश्च रामभक्तिविधायकः। ध्यातो ध्येयो सभः साक्षी चेतश्चैतन्यविग्रहः। ज्ञानदः प्राणदः प्राणो जगत्प्राणसमीरणः। विभीषणप्रियशूरः पिप्पलाश्रयसिद्धिदः। सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः। लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः। चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः। कपिलः कपीशः पुण्यराशिर्द्वादशराशिगः। सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः।
लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्येयो हृषीकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता जगत्कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांस दुराराध्य तपस्साध्यो मरेश्वरः जानकी घनशोकोत्थतापहर्ता परात्परः वाङ्मयः सदसद्रोणपकारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्का विदाहकः पुच्छबन्धो यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेशो लोकेश सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निरुतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः केतुर्मरुद्धोता धाता हर्ता समीरकः मशकीकृतदेवारिः दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजा सेतुबन्धविशारदः स्वाहा स्वधा हविः कव्यं हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रणीनोढ्ढी गतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपाप्मा निष्कलङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवी ह्यापो वह्निर्दिक्काल एव च क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मनः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योद्गीधश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितः सज्जस्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिरनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् सार्वरीपतिः किलिकिल्यारवत्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मस्थूलः सर्वगतः पुमान् अपस्मारहरः स्मृता श्रुतिर्गाधा स्मृतिरन्मनुः स्वर्गद्वारः प्रजाद्वारो मोक्षद्वारः कपीश्वरः नादरूपः परब्रह्मा ब्रह्मा पुरातनः एको नैको जन्म शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः तमोहर्तो निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहज्यसाः बृहत्पादो बृहन्मूर्धा बृहत्स्वपः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहद्गलः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वान् फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्य सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्त्रितश्रीदो दिव्यौषधवशङ्करः शाखामृगः कपीन्द्रश्च पुराणश्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिः कालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताचलत्वज्ञा सत्तत्त्वं तत्त्वप्रकाशकः शुद्धो बद्धो नित्यमुक्तो युक्ताकारो जयप्रदः
प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वञ्चकः सुखः सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यः सन्तः शरभः कलिपावनः रसो रसज्ञः सम्मान सप्तचक्षुश्च भैरवी घ्राणो स्पर्शनं च स्पर्शोऽहङ्कारमानदः नेति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठः च्यवनस्तुम्बुरर्नारदो मनः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रामन्द्रो मन्त्रयुत स्वरः राजेन्द्रो भूपतिः कण्ठमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामगुत्तमः गुणपः कीसपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् कामचित् कामदहनः कामः काम्यफलप्रदः मन्द्राहारी च रक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुभक्तो भयवरप्रदः दर्पः दर्पदो दृप्ता शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभोगो महार्ददः महाकारो महायोगी महातेजा महाज्योतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनसिंहो नित्यो धर्मप्रमोदनः जितामित्रो जयस्सामो विजयो वायुवाहनः जीवदाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः सिद्धार्थसिद्धिदः सिद्धसङ्कल्प सिद्धिहेतुकः सप्तपातालभरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तद्वीपोर्मण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तहोता स्वराश्रयः सप्तछन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधावी कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्नः पुत्रपौत्रदः प्रतिवादिमुख्यस्तम्भोर्दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखघ्नो बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखली कवची खड्गी भ्राजिष्णुर्विष्णु सारथिः बहयोजनविस्तीर्णपुच्छः पुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचग्रहघातकः बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः शतमन्युस्तुतस्तुत्य स्तुतिस्तोता महाबलः समग्रगणशाली च व्यग्रो रक्षो विनाशकः रक्तोघ्नहस्तो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनाथो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो बोद्धा तत्त्वविद्याविशारदः अमोघो मोघवृद्धिश्च इष्टदो निष्टनाशकः अर्धोऽनर्धापहारी च समर्थो रामसेवकः अर्धीधन्यसुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यसेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिः समः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरः नन्दी भृङ्गे च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतांपतिः जगन्नाथः कपिश्रेष्ठ सर्वावास सदाश्रयः सुग्रीवा
नखादिस्तुतशान्त सर्वकर्म प्लवङ्गमः नखदारितरक्षश्च नखायुधविशारदः कुशलसुधन शेषो वासुकिस्तक्षक स्वरः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनासनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरुः किल्यारावहतारातिगर्वः पर्वतभेदनः वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः सुस्वस्थोष्ठास्य हा दुःखशमनः पवनात्मजः पावनः पवनः कान्तो भक्तागस्सहनो बलः मेघनाद रिपुर्मेघनाद संहृतराक्षसः क्षरो क्षरो विनीतात्मा वानरेशा सताङ्गतिः श्रीकण्ठस्थितिकण्ठस्य सहाय सहनायकः अस्थूलस्वननुर्भर्गो देवः संहृतिनाशनः आध्यात्मविद्यासारस्य आध्यात्मकुशलस्सुधीः अकल्मषः सत्यहेतुः सत्यगः सत्यगोचरः सत्यगर्भा सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गस्य वायुवंशोद्भवः सुधीः भद्ररूपो रुद्ररूपः सुरूपश्चित्ररूपधृत् मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोवरः लम्बोष्टः कुण्डली चित्रमाली योगतत्परः विपश्चित्कविरानन्दविग्रहो नन्यशासनः फल्गुनीसूनुरव्यग्रो योगात्मा योगिनां वरः योगवेद्यो योगवक्त्रो योगयोनिर्दिगम्टरः आकारादिक्षकारान्त वर्णनिर्मितविग्रह उलूखलमुखसिंह संस्तुतः परमेश्वरः जङ्घश्लिष्टजानुः श्लिष्टपाणिशिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णु रोचिष्णुर्गसिष्णुस्थानुरेव च हरिरुद्रानुकृद्वृक्षकम्पनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा वीतरागः स्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथो रक्षः प्रभुर्दृढः अष्टाङ्ग्ययोगफलभुक् सत्यसन्धः पुरुष्टुतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वजः योगिनीवृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपु धृतर्दण्डो दशात्मकः अप्रपञ्चः सदाचारा शूरसेनविदारकः वृद्धप्रमोदश्चानन्दसप्तजिह्वापतिर्धरः नवद्वारपुराधारः प्रत्यग्रसामगायकः षट्चक्रधामा स्वर्लोको भयहृन्मानदो मदः सर्ववश्यकरः शक्तिर्नेता चानन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपः सर्वसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः लोहाङ्गः सर्वविद्धन्वी षट्कलः सर्व ईश्वरः फलभुक्फलहन्तश्च हस्तस्य सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थरतः पञ्चविंशतितत्त्वज्ञस्तारकब्रह्मा तत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान् निर्गलः शूलीमाली गर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमालाविभूषणः वनमाली शुभाङ्गश्च श्वेताम्बरो युवा जयो जयपरिवारः सहस्रवदनः कविः शाकिनी ढाकिनी यक्षरक्षो भूतौघभञ्जनः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः
चतुर्नवतिमन्त्रज्ञः पौलश्च बलदर्पः सर्वलक्ष्मीप्रदस्राम सङ्गदप्रिय ईडितः स्मृतिर्बीजं सुरेशानः संसारभयनाशनः उत्तमश्रीपरिवार श्रीभूदुर्गा च कामदृक् सदा गतिर्मातर्विश्वा रामपादाब्ज षट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रिय सुहृत् रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामजानकृद्वीर सदा किंपुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशः प्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः समस्तलोकसाक्षी च समस्तः सुरवन्दितः सीतासमेत श्रीरामपादसेवा धुरन्धरः श्री सीतासमेत श्रीरामपादसेवा धुरन्धर श्री आञ्जनेय सहस्रनामस्तोत्रं सम्पूर्णम्। ओम शांति शांति शांति।